हिरण्मयः अन्तरेण तालुके य एष स्तन इवावलम्पदे सेन्द्रयोनिः यत्रासौके शान्तो विवर्तते व्यपर्चशेर्चकबाले भूरित्यग्नौ प्रतिष्ठति भुवयिति वायो सुवरित्यादित्ये अगयति ब्रह्मणि आप्नोति स्वराज्यम् आप्नोति मनसस्पतिं वाक्पतिर्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्तथो भवति आकाशशरीरं ब्रह्म सत्यात्मप्राणारामं मन आनन्दं शान्तिसमृद्धममृतम् इति प्राचीनयोग्योपास्वा पृथिव्यन्तरिक्षं दिशो वान्दरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आपवोषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अदाध्यात्मं ध्यानो भानबुधा न समानः चक्षुर्श्रोत्रं मनोवाक् तत्तन्ममाघुस्सकृष्णावातिमज्जा एतदिविदाय ऋषिरवोचते भाङ्क्वं वा इदगुं सर्वं भाङ्क्तेनैव भाङ्क्तस्पृणोतीति कोमिति ब्रह्म कोमितीदगुं सर्वं कोमित्येतदनुकृतिः स्मवा अभ्यो श्रावयेत्या श्रावयन्ते कोमिति सामानि गायन्ते भोगं सोमिति शस्त्राणि सगुं सन्ते ओमित्यत्पर्यप्रतिकरं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मणप्रवक्षयन्नाग ब्रह्मोपाप्नवानीति ब्रह्मैवोपाप्नोति कृतञ्जस्वाध्यायप्रवचने च सत्यञ्जस्वाध्यायप्रवचने च तपश्च स्वाध्यायप्रवचने च तमश्च स्वाध्यायप्रवचने च समश्च स्वाध्यायप्रवचने च अग्नयश्च स्वाध्यायप्रवचने च अग्निहोत्रञ्च स्वाध्यायप्रवचने च अतिदयश्च स्वाध्यायप्रवचने च मानुषञ्च स्वाध्यायप्रवचने च प्रजा च स्वाध्यायप्रवचने च प्रजनश्च स्वाध्यायप्रवचने च प्रजातिश्च स्वाध्यायप्रवचने च सत्यमिति सत्यवसाराधीधरः तप इति तपो नित्यपौरिशिष्टिः स्वाध्यायप्रवचने ये वेति नाको मौद्गल्यः तत्तिदपः अगं वृक्षस्य रेरिव एते पृष्ठं गिरेरिव ऊर्ध्वपवित्रो भाजिनी भस्ममृतमस्मि द्रवणं सुवर्चसं सुमेधा अमृतोक्षितः इति त्रिसङ्गोर्वेदानुवचनं वेदमनूच्याचार्यो देवासिनमनुशास्ति सत्यं वद धर्मं चर स्वाध्यायान्मा प्रमदः आचार्याय प्रियन्दनमागृत्य प्रजादन्दं मात्यवच्छेत्सीः सत्यान्न प्रमदितव्यं धर्मान्न प्रमदितव्यं कुशलान्न प्रमदितव्यं बोध्यैन प्रमदितव्यं स्वाध्यायप्रवचनाभ्यान्न प्रमदितव्यं देवपितृकार्याभ्यान्न प्रमदितव्यं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवध्यानि कर्माणि तानि सेवितव्यानि न इतराणि यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि न इतराणि एके चास्मश्रेयागुंसो
ब्राह्मणाः देशान्वयासनेन प्रस्पदितव्यं श्रद्धया देयम् अश्रद्धया देयं श्रिया देयं प्रिया देयं भिया देयं संविदा देयम् अदयदि दे कर्म विचिकित्सा वा वृद्धविचिकित्सा वा स्यात् एतत्र ब्राह्मणाः सम्मर्षिणः युक्ता अयुक्ताः अलोक्षा धर्मकामाः स्युः यदा ते तत्र वर्धेरन् तदा तत्र वर्धेताः अदाप्याज्ञादेश एतत्र ब्राह्मणाः सम्मर्षिणः युक्ता अयुक्ताः अलोक्षा धर्मकामाः स्युः यदा ते तेषु वर्धे तदा तेषु वर्धेताः एष आदेशः एष उपदेशः एषा वेदोपनिषत् एतदनुशासनम् एवमुपासितव्यम् एवमुक्तैतदुपास्यं सन्नो मित्रस्सं वरुणः सन्नो भवत्वर्यमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशं ऋतमवादिशं सत्यमवादिशं तन्मावेद तद्वक्तारमावेद आवेन्माम् आवेन्वक्तारम् ॐ शान्तिः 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 सहना भवतु सहनं पुनक्तु सगमेत्यं करवावहै तेजस्विनामधीतवस्तमाविद्विषावहै ॐ शान्तिः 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 ब्रह्मविदा आप्नोति परं तदेशाप्यक्ता सत्यं ज्ञानमनन्तं ब्रह्म यो वेदनिहितं गुहायां परमेऽप्योमन् सोऽस्नुते सर्वान् कामान् सः ब्रह्मणा विभश्चितेति रुद्रं शमकं तैत्रीय उपनिषत् अपरं पंचसूक्तம் எல்லாரும் செய்யணும் सभायेष पुरुषोन्नरसमयः तस्येतमेव शिरः अयं दक्षिणपक्षः अयमुत्तरपक्षः अयमात्मा इदं बुद्धं प्रतिष्ठा तदप्येष श्लोको भवति अन्नात्मै प्रजा प्रजायन्ते यागाश्च पृथिवीकं सृजाः अतो अन्नेनैव जीवन्ति अदैनदभियन्यन्ततः अन्नगुं हि भूतानां ज्येष्ठं तस्मात् सर्वौषधमुच्यते सर्वं वैदेन्नमाप्नुवन्ति येन्नं ब्रह्मोपासते अन्नगुं हि भूतानां ज्येष्ठं तस्मात् सर्वौषधमुच्यते अन्नात् भूतानि जायन्ते यादान्यन्येन वर्धन्ते अत्यतेति च भूतानि तस्मादन्नं ददुच्यत इति तस्मात् त्वा एतस्मादन्नरसमयात् अन्योन्दर आत्मा प्राणमयः तेनैष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविदताम् अन्वयं पुरुषविदः तस्य प्राण एव शिरः व्यानो दक्षिणपक्षः अपान उत्तरपक्षः आकाश आत्मा पृथिवी पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति प्राणं देवा अनुप्राणन्ति मनुष्यात् प्रसवश्चये प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यते सर्वमेव त आयुर्यन्ति ये प्राणं ब्रह्मोपासते प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यते इति
तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्मात्मा एतस्मात् प्राणमयात् अन्योन्दर आधाय तेनैष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविददाम् अन्वयं पुरुषविदः तस्य यजुरेव शिरः ऋक्दक्षिणपक्षः सामोत्तरपक्षः आतेश आत्मा अदर्वाङ्गिरसः पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति यतो वाचो निवर्तन्ते अप्राप्य मनसा सगा आनन्दं ब्रह्मणो विद्वान् न विवेदि कदाचनेति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्मात् वा एतस्मात् मनोमयात् अन्योन्दर आत्मा विज्ञानमयः तेनैष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविददाम् अन्वयं पुरुषविदः तस्य श्रद्धैव शिरः कृतं दक्षिणपक्षः सत्यमुत्तरपक्षः योग आत्मा महपुच्छं प्रतिष्ठा तदप्येष श्लोको भवति विज्ञानं यज्ञं दनुदे कर्माणि दनुदेऽपि च विज्ञानं देवा सर्वे ब्रह्मज्येष्ठमुपासते विज्ञानं ब्रह्म चेत्वेत कस्माच्चन्न प्रमाद्यते शरीरे पाप्मनो हित्वा सर्वान् कामान् समश्नुत इति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्मात् वा एतस्मात् विज्ञानमयात् अन्योन्दर आत्मानन्दमयः तेनैष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविददाम् अन्वयं पुरुषविदः तस्य प्रियमेव शिरः मोदो दक्षिणपक्षः प्रमोद उत्तरपक्षः आनन्द आत्मा ब्रह्मपुच्छं प्रतिष्ठा तदप्येष श्लोको भवति असन्नेव स भवति असद्ब्रह्मेति वेद चेत् अस्ति ब्रह्मेति चेत् वेद सन्दमेनन्दतो विदुर्ति तस्यैष एव शारीर आत्मा अदादोऽनुप्रश्नाः उदा विद्वानमं लोकं प्रेत्य कश्चन गच्छति आहो विद्वानमं लोकं प्रेत्य कश्चित् समश्नुता सोगामयदा बहुस्यां प्रजा ये येति सदपोदप्यदा सदपस्तत्वा इदं सर्वमसृजत यदिदं किञ्च तत्पृष्ट्वा तदेवानुप्राविशत् तदनुप्रविश्य सत्यच्चत्ता भवत् निरुक्तञ्च निरुक्तञ्च निलयनञ्च निलयनञ्च विज्ञानञ्च विज्ञानञ्च सत्यञ्च हृदञ्च सत्यमभवत् यदिदं किञ्च तत्सत्यमित्याचक्षते तदप्येष श्लोको भवति असत्वा इदमग्र आसीत् ततो वै सदसायत तदात्मानः स्वयमकुरुत तस्मादत्सुकृतमुच्यत इति तद्वै सत्सुकृतं रसो वै सः रसक्येवायं लत्वानन्दी भवति गोक्येवान्यात् प्राण्यात् यदेष आकाश आनन्दो न स्यात् एष क्येवानन्दयाति यदा क्येवैष एतस्मिन् नृत्येनां ये निरुक्ते निलयने भयं त्रिदिष्टां विन्दते अदसो भयं गतो भवति यदा क्येवैष एतस्मिन् निरमन्दरं गुरुते अदस्य भयं भवति तत्त्वेव भयं विदुषो मन्वानस्य तदप्येष श्लोको भवति भीषास्मात् पादपवदे भीषोदेति सूर्यः भीषास्मादग्निचेन्द्रश्च
मृत्युर्धावति पञ्चम इति सैषानन्दस्य मीमागुंसा भवति युवा स्यात् साधु युवाद्यायागग आशिष्टो दृढिष्टो बलिष्ठः तस्येयं पृथिवी सर्वा विद्यस्य पूर्णा स्यात् स एको मानुष आनन्दः ते ये सतं मानुष आनन्दाः स एको मनुष्यगन्धर्वाणामानन्दः श्रोत्रियस्य च कामगधस्य ते ये सतं मनुष्यगन्धर्वाणामानन्दाः स एको देवगन्धर्वाणामानन्दः श्रोत्रियस्य च कामगधस्य ते ये सतं देवगन्धर्वाणामानन्दाः स एकपितॄणां चिरलोकलोकानामानन्दः श्रोत्रियस्य च कामगधस्य ते ये सतं पितॄणां चिरलोकलोकानामानन्दाः स एक आजानजानां देवानामानन्दः श्रोत्रियस्य च कामगधस्य ते ये सतमाजानजानां देवानामानन्दः स एककर्मदेवानां देवानामानन्दः ये कर्मणा देवानभियन्ति श्रोत्रियस्य च कामगधस्य ते ये सतं कर्मदेवानां देवानामानन्दः स एको देवानामानन्दः श्रोत्रियस्य च कामगधस्य ते ये सतं देवानामानन्दः स एक इन्द्रस्यानन्दः श्रोत्रियस्य च कामगधस्य ते ये सतमिन्द्रस्यानन्दः स एको बृहस्पतेरानन्दः श्रोत्रियस्य च कामगधस्य ते ये सतं बृहस्पतेरानन्दः स एक प्रजापतेरानन्दः श्रोत्रियस्य च कामगधस्य ते ये सतं प्रजापतेरानन्दः स एक ब्रह्मण आनन्दः श्रोत्रियस्य च कामगधस्य स यच्चायं पुरुषे यश्च सवादित्ये स एकः स एवं विद अस्मान् लोकान् प्रेत्य एदमन्नमयमात्मानोपसङ्क्रामति एदं प्राणमयमात्मानोपसङ्क्रामति एनं मनोमयमात्मानोपसङ्क्रामति एदं विज्ञानमयमात्मानोपसङ्क्रामति एदमानन्दमयमात्मानोपसङ्क्रामति तदप्येष श्लोको भवति यतो वाचो निवर्तन्ते अप्राप्यमनसा जगा आनन्दं ब्रह्मणो विद्वान् न विभेदि कुतश्च नेति येदकुकुंहपानतपति किमककुं साधुना करवं किमकं पापमकरवमिति स य एवं विद्वानेते आत्मानः स्पृणुते उपेक्ये वैषयेते आत्मानः स्पृणुते य एवं वेद यत्युपनिषत् सहना भवतु सहनं पुनक्तु सखवीर्यं करवावकै तेजस्विनावधीतमस्तु मा विद्विषावकै ॐ शान्तिः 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 ब्रह्मरुणिः करुणं वितरमुपचचार अदेहि भगवो ब्रह्मेति तस्मा एतद्ब्रोवाच अन्नं प्राणं चक्षुर्श्रोत्रं मनोवाचमिति तहुंहोवाच यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्प्रियन्तपि संविशन्ति तद्विजिज्ञासस्व तद्ब्रह्मेति सतपोतप्यत सतपत्तत्वा अन्नं ब्रह्मेति व्यजानात् अन्नाद्येव कल्विमानि भूतानि जायन्ते अन्नेन जातानि जीवन्ति अन्नं प्रयन्तपि संविशन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपचचार अदीहि भगवो ब्रह्मेति तहुंहोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सतपोतप्यत सतपस्तत्वा प्राणो ब्रह्मेति व्यजानात्
प्राणात्येव कल्पिमानि भूतानि जायन्ते प्राणेन जातानि जीवन्ते प्राणं प्रयन्तमि संविशन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपसचार अतीहि भगवो ब्रह्मेति अहंघोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सतपोतप्यत सतपस्तत्त्वा मनो ब्रह्मेत्युपजानात् मनसोऽप्येव कल्पिमानि भूतानि जायन्ते मनसा जातानि जीवन्ते मनःप्रयन्तमि संविशन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपसचार अतीहि भगवो ब्रह्मेति तहुंघोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सतपोतप्यत सतपस्तत्त्वा विज्ञानं ब्रह्मेत्युपजानात् विज्ञानात्येव कल्पिमानि भूतानि जायन्ते विज्ञानेन जातानि जीवन्ते विज्ञानं प्रयन्तमि संविशन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपसचार अतीहि भगवो ब्रह्मेति तहुंघोवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सतपोतप्यत सतपस्तत्त्वा आनन्दो ब्रह्मेत्युपजानात् आनन्दात्येव कल्पिमानि भूतानि जायन्ते आनन्देन जातानि जीवन्ते आनन्दं प्रयन्तमि संविशन्तीति तत् सैशापात्मविवारुणी विद्या परमेभ्योमन् प्रतिष्ठिता य एवं वेद प्रतिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया वसुभिर्ब्रह्मवर्चसेन महान् कीर्त्या अन्नं न निन्द्यात् तत्प्रतं प्राणो वा अन्नं शरीरमन्नादं प्राणे शरीरं प्रतिष्ठितं शरीरे प्राणप्रतिष्ठितः तदेतदन्नमन्ये प्रतिष्ठितं स य एतदन्नमन्ये प्रतिष्ठितं वेद प्रतिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया वसुभिर्ब्रह्मवर्चसेन महान् कीर्त्या अन्नं न परिचक्षेत तत्प्रतम् आपो वा अन्नं ज्योतिरन्नादम् अप्सज्योतिप्रतिष्ठितं ज्योतिष्यावप्रतिष्ठिताः तदेतदन्नमन्ये प्रतिष्ठितं स य एतदन्नमन्ये प्रतिष्ठितं वेद प्रतिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया वसुभिर्ब्रह्मवर्चसेन महान् कीर्त्या अन्नं वधुपुर्वीथ तत्प्रतं पृथिवी वा अन्नम् आकाशोन्नादः पृथिव्यामाकाशप्रतिष्ठितः आकाशे पृथिवी प्रतिष्ठिता तदेतदन्नमन्ये प्रतिष्ठितं स य एतदन्नमन्ये प्रतिष्ठितं वेद प्रतिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया वसुभिर्ब्रह्मवर्चसेन महान् कीर्त्या न कञ्चनवसतौ प्रत्यचक्षेत तत्प्रतं तस्मात्यया गया च विदया पक्वन्नं प्राप्नुयात् अरात्यस्मा अन्नमित्याचक्षते एतद्वै मुगतो अन्नगं रात्रं मुगतोऽस्मा अन्नगं रात्यते एतद्वै मत्यतो अन्नगं रात्रं मत्यतोऽस्मा अन्नगं रात्यते एतद्वा अन्धतो अन्नगं रात्रम् अन्धतोऽस्मा अन्नगं रात्यते य एवं वेद क्षेम इति वासि योगक्षेम इति प्राणापानयोः कर्मेति हस्तयोः गतिरिति पादयोः विमुक्तिरिति वायो इति मानुषी समाज्ञाः अथ दैवीः तृप्तिरिति वृष्टौ बलमिति विद्युति स इति वसुषु ज्योतिरिति नक्षत्रेषु प्रजामित्रमृतमानन्दयुत्युभस्ते सर्वमित्याकाशे तत्प्रतिष्ठेत्युभासीद
प्रतिष्ठावान् भवति तन्मग इत्युपासीत महान् भवति तन्मन इत्युपासीत मानवान् भवति तन्नम इत्युपासीत नम्यन्ते अस्मै कामाः तद्ब्रह्मेत्युपासीत ब्रह्मवान् भवति तद्ब्रह्मणः परिमरयत्युपासीत पर्येणं म्रियन्ते द्विसहस्रपत्नाः पर्येभ्यः प्रादुर्व्याः स यच्चायं पुरुषे यश्च स वादित्ये स एकः स य एवं विद् अस्मान् लोकात् प्रेत्य एदमन्नमयमात्मानोपसङ्क्रम्य एदं प्राणमयमात्मानोपसङ्क्रम्य एदं मनोमयमात्मानोपसङ्क्रम्य एदं विज्ञानमयमात्मानोपसङ्क्रम्य एतमानन्दमयमात्मानोपसङ्क्रम्य कामरूप्यनुसञ्चरन् एतत्सामकान्यन्नास्ते पूर्णं देवेभ्यो अमृतस्य यो मा ददाति स इदे अहमन्नमन्नमदमात्मि अहं विस्मं भुवनमभवां सुवर्णज्योतिः वेद यद्युपनिषत् सहना भवतु सहनौ भुनक्तु सगवेर्यं करवावगै तेजस्विनावधेतमस्तमाविद्विषावगै ॐ शान्तिः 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 हरिः ओम् पञ्चसुत्तम स्वामी पञ्चसुत्तम सन्नो मित्रशम्वरुणः सन्नो भवद्वर्यः सन्नो बृहस्पतिः सन्नो विष्णुरुरक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवद तद्वक्तारमवद अवधु माम् अवधु वक्तारम् ॐ शान्ति शान्ति शान्तिः सन्नो मित्रशम्वरुणः सन्नो भवद्वर्यमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुरक्रमः नमो नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशं ऋतमवादिशं सत्यमवादिशं तन्मामावीदे तद्वक्तारमावीदे आवीद्माम् आवीद्वक्तारम् शान्तिः शान्तिः सहना भवतु सहनो भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 नमो वाचे याचोदिता याचादिदिता तस्यै वाचे नमो नमो वाचे वाचस्पतये नमर्षिभ्यो मन्त्रकेभ्यो मन्त्रपतिभ्यो मामर्षय पराजन्मामृषेः मन्त्रगता मन्त्रपदे पराजां वैश्यदेवे वाजमत्या मुदस्थान् जुष्टाहान् देवेभ्यः सन्ममेभ्यो सर्वविदिवे सन्भविष्यमिदं जगते गन्मसन्थस्य तोर्यस्य ब्रह्म प्रजापति वदिष्ये भवनं वदिष्ये तेजो वदिष्ये तपो वदिष्ये
ईशा वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मात् उपस्तरणं मे प्रजाये बदोरां भूयासमुपस्तरणमहं प्रजाये बदोरां प्राणापाना मृत्योर्मापादं प्राणापानर्मामाहादिष्ठं मदवदिष्ये मदजनिष्ये मदवक्ष्यामि मदवदेन् देवेभ्यः वादमध्याजगं शुश्रूषेण्याः मनुष्येभ्यस्तन्वा भवन्तु शोभाये पितरो न वदन्तो ॐ शान्ति शान्ति शान्तिः तच्छयोरावृणीमहे गादयज्ञाय गादयज्ञपदये देवी स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगादिभेषजं सञ्जदश्वदे ॐ शान्ति शान्ति शान्तिः जातवेदसे जनवामि सोममरादि यतोनितः दिवेतः सनपरुषदति दुर्गानि विश्वानावेव सिन्धं दुरितात्यग्निः तामग्निवर्णान् तपसा ज्वलन्ते वैरोचने कर्मफले चतुष्टाः दुर्गां देवीगं शरणमहं प्रवचे सदरसि दरसे नमः आज्ञे त्वं भारयानव्यो अस्मान् स्वस्ति विरुद्ध दुर्गानि विश्वा पूच्य विद्वे बहुलान उर्वे भवातो गातनयाय संयोः विश्वानि न दुर्गः जातवेद सिन्धर्ननावाधुरिदादिपुरजे आज्ञे ध्रुवन्मनसा ज्ञानोः अस्माकं भोज्यविदा धनूनाः वृदनाजिदगं सहमान उग्रमग्निगं हवेम परमा सदस्तात् गानि विश्वाक्षामग्देवादिदुरितात्यज्ञे प्रज्ञोषकमेध्योद्वरे स धनाश्च दानव्यशतसि स्वाञ्जाग्ने धनवं विप्रयस्वास्मभ्यञ्जतो भगमयजस्व तमिळ் கொடுங்க गोवेदिष्टमे जनिशक्तं तवेहेन्द्रविष्टोरन सञ्जरेम नागस्य विष्टमपि संवचाना वैष्णवे लोके हमादयन्ता कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् हिरण्यवर्णां हरणे सुवर्णधरशतां चन्द्रां हिरण्मयी लक्ष्मीं जातवेदामभावः ताम आवह जातवेदो लक्ष्मीमनपगामिनीः यस्यां हिरण्यं विद्येयङ्गावस्तुं पुरुषानः अश्वपोर्धामधमध्यामस्तिनाथप्रवचने श्रियं देवे पुष्पये श्रीमादेवे दुषदां प्राकारा मात्रा ज्वलन्ते तृप्तान् तर्पयन्ते पद्मे सदां पद्मवर्णान्तां विहो पुष्पये श्रियं चन्द्रां विशाखां सदां ज्वलन्ते श्रियं लोके देवतिष्ठां तारा तामर्पयेनें शरणमां प्रपद्ये आदित्यवर्णे तपसा वनस्पतिविश्वोच विल्वः तत्सपनाया लक्ष्मीः उभयधुमां सेवककीर्तिश्चबलिनासः प्रातर्भोधास्तिराजेष्टं जेष्ठ्यमद्यन्ते मे क्षुद्यभाषामलां जेष्ठां लक्ष्मीनाजयाम्यहम् गन्धद्वारान्तरादर्शानि च पृष्ठाञ्जलिश्रीः ईश्वरीं सर्वभूतानान्तामिव मुष्मये श्रियं मनसक्का ममाघोल्यं वाजसत्यमधीमहे दशः कर्तमेलप्रजा बोधा महि सम्भव कर्तमा श्रियं वाजय मे कुले मातरमश्वमालिने आपसद्गामे ऋषज मे गृहे ऋषदेवे वाजरं श्रियं वाजय मे कुले आर्द्रां पुष्कलने पुष्टिसुवर्णां हेममालिने सूर्यां हिरण्मयी लक्ष्मीं जातवेदामभावः आर्द्रा यस्करणीं जष्टिं विकलां पद्ममालिनी चन्द्रां हिरण्मयी लक्ष्मीं जातवेदामभावः तामावह जातवेदो लक्ष्मीमनपगामिनीः यस्यां हिरण्यं प्रबोधङ्गावोधास्योऽस्मा महादेवी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्रेर्वच सुमायुष्यमारोग्यमाविधाशोभं धनं वजं वह पत्रलाभं सदसं वत्सरं दीर्घम् ॐ ऐं ह्रीं श्रीं क्लीं श्रीं ॐ नमो भगवते महासुदर्शनाय महाचक्राय महाज्वालाय महापुरुषाय महाविष्णवे भो भो महासुदर्शन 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 यजमानस्य सह कुटुम्बस्य प्रतिबन्धकादे उद्योह प्रतिबन्धकादे सर्वदोषनिवृत्तिद्वारा निर्विघ्नेन चित्रमेव शीघ्रमेव उद्योह प्राप्ति
प्राप्ति अनुरूप वरलाभ पूर्व देहि देहि सर्वतो नाशय नाशय सर्वशत्रूंश्चाडयोच्चाडय सर्वदुरितं हन हन सर्वरोगमर्धय मर्दय सर्वविषविध्वंसय विध्वंसय सर्वविचारान् संहर संहर सर्वभयं शमय शमय सर्वविद्यां लयश्च प्रयच्छ सर्वधनानि आकर्षय आकर्षय सर्वसौभाग्यं गुरु गुरु ओम ओम श्रीं श्रीं क्लीं क्लीं ग्रां ग्रां ह्रीं ह्रीं ह्रूं ह्रूं ह्रैं ह्रैं हरां हां हर हर फट् फट् दह दह हन हन भीषय भीषय सर्वरक्षात्मने महासदर्शनाय दीत्रे ज्वालापरिताय सर्वदिक्षोपनकराय ओम श्रीं निश्रौं ओम नमो नारायणाय सहस्रारुं भद्ब्रह्मणे वरं ज्योतिषे ओम श्रीं क्लीं श्रीं ह्रीं ऐं ओम ह्रीं भट् स्वाहा ओम ऐं ह्रीं श्रीं क्लीं श्रीं ओम नमो भगवते महासुदर्शनाय महाचक्राय महाज्वालाय महापुरुषाय महाविष्णवे भो भो महासुदर्शन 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 यजमानसुतः कुटुम्बस्य सर्वशत्रूनुच्चाडय उच्चाडय सर्वदुरितं गणगण सर्वरोगं मर्दय मर्दय सर्वविषं विध्वंसय विध्वंसय सर्वाभिचारां संहर संहर सर्वभयं शमय शमय सर्वविद्यां प्रयच्छ प्रयच्छ सर्वधनानि आकर्षय आकर्षय सर्वसौभाग्यम् आरोग्यं कुरु कुरु ओम ओम श्रीं श्रीं क्लीं क्लीं ह्रां ह्रां ह्रीं ह्रीं ह्रूं ह्रूं ह्रैं ह्रैं ह्रौं ह्रौं ह्रः ह्रः फट् फट् दग दग हन हन भीषय भीषय सर्वरक्षात्मने महासुदर्शनाय धीत्रे ज्वालापरीताय सर्वदेक्षोमनगराय ओम ह्रीं क्षौं नमो नारायणाय सहस्रारुं भट्ब्रह्मणे परं ज्योतिषे ओम श्रीं क्लीं श्रीं ह्रीं ऐं ओम हुं फट् स्वाहा ओम ऐं ह्रीं श्रीं क्लीं श्रीं ओम नमो भगवते महासुदर्शनाय महाचक्राय महाज्वालाय महापुरुषाय महाविष्णवे भो भो महासुदर्शन महासुदर्शन यजमानस्य कुटुम्बस्य उद्योगप्रतिबन्धकादि निर्विघ्नेन शीघ्रमेव उद्योगप्राप्तिम् अनुरूपवरला पूर्वः प्राप्तिं च देहि देहि सर्वापदो नाशय नाशय सर्वशत्रूनुच्चाडय उच्चाडय सर्वदुरितं गणगण सर्वरोगं मर्दय मर्दय सर्वविषं विध्वंसय विध्वंसय सर्वाभिचारां संहर संहर सर्वभयं शमय शमय सर्वविद्यां प्रयच्छ प्रयच्छ सर्वधनानि आकर्षय आकर्षय सर्वसौभाग्यम् आरोग्यं कुरु कुरु ओम ओम श्रीं श्रीं क्लीं क्लीं ह्रां ह्रां ह्रीं ह्रीं ह्रूं ह्रूं ह्रैं ह्रैं ह्रौं ह्रौं ह्रः ह्रः फट् फट् दग दग हन हन भीषय भीषय सर्वरक्षात्मने महासुदर्शनाय धीत्रे ज्वालापरीताय सर्वदेक्षोमनगराय ओम ह्रीं क्षौं नमो नारायणाय सहस्रारुं भट्ब्रह्मणे परं ज्योतिषे ओम श्रीं क्लीं श्रीं ह्रीं ऐं ओम हुं फट् स्वाहा ओम ऐं ह्रीं श्रीं क्लीं श्रीं ओम नमो भगवते महासुदर्शनाय महाचक्राय महाज्वालाय महापुरुषाय महाविष्णवे भो भो महासुदर्शन महासुदर्शन निर्विघ्नेन शीघ्रमेव उद्योगप्राप्तिम् अनुरूपवरला पूर्वः सर्वापदो नाशय नाशय सर्वशत्रूनुच्चाडय उच्चाडय सर्वदुरितं गणगण सर्वरोगं मर्दय मर्दय सर्वविषं विध्वंसय विध्वंसय सर्वाभिचारां संहर संहर सर्वभयं शमय शमय सर्वविद्यां प्रयच्छ प्रयच्छ सर्वधनानि आकर्षय आकर्षय सर्वसौभाग्यम् आरोग्यं कुरु कुरु ओम ओम श्रीं श्रीं क्लीं क्लीं ह्रां ह्रां ह्रीं ह्रीं ह्रूं ह्रूं ह्रैं ह्रैं ह्रौं ह्रौं ह्रः ह्रः फट् फट् दग दग हन हन भीषय भीषय सर्वरक्षात्मने महासुदर्शनाय धीत्रे ज्वालापरीताय सर्वदेक्षोमनगराय ओम ह्रीं क्षौं नमो नारायणाय सहस्रारुं भट्ब्रह्मणे परं ज्योतिषे ओम श्रीं क्लीं श्रीं ह्रीं ऐं ओम हुं फट् स्वाहा ओम ऐं ह्रीं श्रीं क्लीं श्रीं ओम नमो भगवते महासुदर्शनाय महाचक्राय महाज्वालाय महापुरुषाय महाविष्णवे भो भो महासुदर्शन महासुदर्शन निर्विघ्नेन शीघ्रमेव उद्योगप्राप्तिम् अनुरूपवरला पूर्वः सर्वापदो नाशय नाशय सर्वशत्रूनुच्चाडय उच्चाडय
सर्वदुरिदं गणगण सर्वरोगं मर्दय मर्दय सर्वविषं विध्वंसाय विध्वंसाय सर्वाभिचारां संगर संगर सर्वभयं समय समय सर्वविद्यां प्रयच्छ प्रयच्छ सर्वधनानि आकर्षय आकर्षय सर्वसौभाग्यमारोग्यं कुरु कुरु ओम ओम श्रीं श्रीं क्लीं क्लीं ह्रां ह्रां ह्रीं ह्रीं ह्रूं ह्रूं ह्रैं ह्रैं ह्रौं ह्रौं ह्रग ह्रग फट् फट् दग दग घन घन भीषय भीषय सर्वरक्षात्मने मगासुवर्सनाय दीप्त्रे ज्वालापरीदाय सर्वदेक्षोमनगराय ओम ह्रीं क्षौं नमो नारायणाय सहस्रार हुं फट् ब्रह्मणे परञ्ज्योतिषे ओम श्रीं क्लीं श्रीं ह्रीं ऐं ओम हुं फट् स्वाहा ओम ऐं ह्रीं श्रीं क्लीं श्रीं ओम नमो भगवते महास्वर्चनाय महाचक्राय महाज्वालाय महापुरुषाय महाविष्णवे भवो महास्वर्चन यजमानस्य सगुणमस्य उद्योग प्रतिबन्धकाय सर्वदोषनिवर्तिद्वारा शीघ्रमेव उद्योगप्राप्तिं मनुरूपवरलाः सर्वापदो नाशय नाशय सर्वशत्रूनुच्चाटय उच्चाटय सर्वदुरिदं गणगण सर्वरोगं मर्दय मर्दय सर्वविषं विध्वंसय विध्वंसय सर्वाभिचारां संगर संगर सर्वभयं समय समय सर्वधनानि आकर्षय आकर्षय सर्वसौभाग्यमारोग्यं कुरु कुरु ओम ओम श्रीं श्रीं क्लीं क्लीं ह्रां ह्रां ह्रीं ह्रीं ह्रूं ह्रूं ह्रैं ह्रैं ह्रौं ह्रौं ह्रग ह्रग फट् फट् दग दग घन घन भीषय भीषय सर्वरक्षात्मने महास्वर्चनाय दीप्त्रे ज्वालापरीदाय सर्वदेक्षोमनगराय ओम ह्रीं क्षौं नमो नारायणाय सहस्रार हुं फट् ब्रह्मणे परञ्ज्योतिषे ओम श्रीं क्लीं श्रीं ह्रीं ऐं ओम हुं फट् स्वाहा सौभाग्यमारोग्यं कुरु ओम ओम श्रीं श्रीं क्लीं क्लीं ह्रीं ह्रीं ह्रैं ह्रैं ह्रौं ह्रौं फट् फट् दग दग घन घन भीषय भीषय सर्वरक्षात्मने महास्वर्चनाय दीप्त्रे ज्वालापरीदाय सर्वदेक्षोमनगराय ओम ह्रीं क्षौं नमो नारायणाय सहस्रार हुं फट् ब्रह्मणे परञ्ज्योतिषे ओम श्रीं क्लीं श्रीं ह्रीं ऐं ओम हुं फट् स्वाहा ओम ऐं ह्रीं श्रीं क्लीं श्रीं ओम नमो भगवते महास्वर्चनाय महाचक्राय महाज्वालाय महापुरुषाय महाविष्णवे भवो महास्वर्चन महास्वर्चनाय यजमानस्य सगुणमस्य उद्योगप्राप्तिद्वारा सर्वरोगं मध्ये मन्त्र सर्वशं विद्धं च सर्वाभिचारां संग्रहं समय समय सर्वज्ञां प्रयच्छ प्रयच्छ सर्वधनानि आकर्ष्य आकर्ष्य सर्वसौभाग्यमारोग्यं कुरु ओम ओम श्रीं श्रीं क्लीं क्लीं ह्रां ह्रां ह्रीं ह्रीं ह्रैं ह्रैं ह्रौं ह्रौं ह्रग ह्रग फट् फट् दग घन घन भीषय भीषय सर्वरक्षात्मने महास्वर्चनाय दीप्त्रे ज्वालापरीदाय सर्वदेक्षोमनगराय ओम ह्रीं क्षौं नमो नारायणाय सहस्रार हुं फट् ब्रह्मणे परञ्ज्योतिषे ओम श्रीं क्लीं श्रीं ह्रीं ऐं ओम हुं फट् स्वाहा ओम ऐं ह्रीं श्रीं क्लीं श्रीं ओम नमो भगवते महास्वर्चनाय महाचक्राय महाज्वालाय महापुरुषाय महाविष्णवे भवो महास्वर्चनाय यजमानस्य सगुणमस्य उद्योगप्राप्तिद्वारा सर्वज्ञानशीघ्रमोद्योगप्राप्तिं मनुरूपवरलापूर्वक सर्वापदो नाशय नाशय सर्वशत्रूनुच्चाटय उच्चाटय सर्वदुरिदं गणगण सर्वरोगं मर्दय मर्दय सर्वाभिचारां संगर संगर सर्वभयं समय समय सर्वविद्यां प्रयच्छ प्रयच्छ सर्वधनानि आकर्ष्य आकर्ष्य सर्वसौभाग्यमारोग्यं कुरु कुरु ओम ओम श्रीं श्रीं क्लीं क्लीं ह्रां ह्रां ह्रीं ह्रीं ह्रैं ह्रैं ह्रौं ह्रौं ह्रग ह्रग फट् फट् दग दग घन घन भीषय भीषय सर्वरक्षात्मने महास्वर्चनाय दीप्त्रे ज्वालापरीदाय सर्वदेक्षोमनगराय ओम ह्रीं क्षौं नमो नारायणाय सहस्रार हुं फट् ब्रह्मणे परञ्ज्योतिषे ओम श्रीं क्लीं श्रीं ह्रीं ऐं ओम हुं फट् स्वाहा
धन्वंतरी स्वामी धन्वंतरी 11 आवर्ति 10 பேர் இருக்கோம். ओम नमो भगवते वासुदेवाय धन्वन्तरे स्वामिनाथाय नमः। ओम नमो भगवते वासुदेवाय धन्वन्तरे स्वामिनाथाय देवनाथाय महाविष्णवे नमः। ओम नमो भगवते वासुदेवाय धन्वन्तरे श्री महाविष्णवे नमः। ओम नमो भगवते वासुदेवाय धन्वन्तरे अमृतकलशस्थाय सर्वामिमनाथाय त्रैलोक्य श्री महाविष्णवे नमः। ओम नमो भगवते वासुदेवाय धन्वन्तरे अमृतकलशस्थाय सर्वामिमनाथाय त्रैलोक्यनाथ महाविष्णवे नमः। ओम नमो भगवते वासुदेवाय धन्वन्तरे अमृतकलशस्थाय सर्वामिमनाथाय त्रैलोक्यनाथाय श्री महाविष्णवे नमः। ओम नमो भगवते वासुदेवाय धन्वन्तरे अमृतकलशस्थाय सर्वामिमनाथाय त्रैलोक्यनाथाय श्री महाविष्णवे नमः। ओम नमो भगवते वासुदेवाय धन्वन्तरे अमृतकलशस्थाय सर्वामिमनाथाय त्रैलोक्यनाथाय श्री महाविष्णवे नमः। ओम नमो भगवते वासुदेवाय धन्वन्तरे अमृतकलशस्थाय सर्वामिमनाथाय
त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः ओं नमो भगवते वासुदेवाय धन्वन्तरे त्रैलोक्यनाथाय श्रीमहाविष्णवे नमः महाविष्णुं जलन्दं सर्वतोमुखं सुमम्बेष्णं भद्रं नृत्यमर्त्यनमामिकम् उग्रं वीरं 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 महाविष्णुं जलन्दं सर्वतोमुखं सुमम्बेष्णं भद्रं नृत्यमर्त्यनमामिकम् महाविष्णुं जलन्दं सर्वतोमुखं सुमम्बेष्णं भद्रं नृत्यमर्त्यनमामिकम् उग्रं वीरं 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 महाविष्णुं जलन्दं सर्वतोमुखं सुमम्बेष्णं भद्रं नृत्यमर्त्यनमामिकम् सुमम्बेष्णं भद्रं नृत्यमर्त्यनमामिकम् उग्रं वीरं महाविष्णुं जलन्दं सर्वतोमुखं सुमम्बेष्णं भद्रं नृत्यं नमाम्यहम् त्र्यम्बकं त्र्यम्बष्टिवर्धनम् उर्वारुकमगमदनान् मृत्योर्मुक्षे मां त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् त्र्यम्बके जामे सुगन्धिं पुष्टिवर्धनम् ओम जोम सह सहजो मोमुर्वारुकमन्दनां चोर्मुखे मामृतादे त्र्यम्बके जामे सुगन्धिं पुष्टिवर्धनम् ओम जोम सह सहजो मोम उर्वारुकमन्दनां चोर्मुखे मामृतादे ओम जोम सह सहजो मोम उर्वारुकमन्दनां चोर्मुखे मामृतादे त्र्यम्बके जामे सुगन्धिं पुष्टिवर्धनम् ओम जोम सह सहजो मोम उर्वारुकमन्दनां चोर्मुखे मामृता त्र्यम्बके जामे सुगन्धिं पुष्टिवर्धनम् ओम जोम सह सहजो मोम उर्वारुकमन्दनां चोर्मुखे त्र्यम्बके जामे सुगन्धिं पुष्टिवर्धनम् ओम जोम सह सहजो मोम उर्वारुकमन्दनां चोर्मुखे मामृतादे त्र्यम्बके जामे सुगन्धिं पुष्टिवर्धनम् ओम जोम सह सहजो मोम उर्वारुकमन्दनां सुगन्धिं पुष्टिवर्धनम् ओम जोम सह सहजो मोम उर्वारुकमन्दनां चोर्मुखे मामृतादे त्र्यम्बके जामे सुगन्धिं पुष्टिवर्धनम् सहजो मोम उर्वारुकमन्दनां चोर्मुखे मामृतादे இன்னைக்கு பூரா எவ்வளவு வேணாலும் சொல்லிட்டே இருக்கலாம் ஓம் ஜோம் சஹ சஹஜோ ஓம் உர்வாருகமந்தனாம் சோமுகே மாமృతాதே त्र्यम्बके जामे सुगन्धिं पुष्टिवर्धनम् ओम जोम सह सहजो ओम उर्वारुकमन्दनां चोमुखे मामृतादे त्र्यम्बके जामे सुगन्धिं पुष्टिवर्धनम् ओम जोम सह सहजो ओम उर्वारुकमन्दनां चोमुखे मामृतादे त्र्यम्बके जामे सुगन्धिं पुष्टिवर्धनम् ओम जोम सह सहजो ओम उर्वारुकमन्दनां चोमुखे मामृतादे त्र्यम्बके जामे सुगन्धिं पुष्टिवर्धनम् உடம்பு படுத்திடுதுன்னா இந்த ஜபத்தை பண்ணினாவே 108 ஹவருக்கு பண்ணினா உடம்புல இருக்கிறவங்கெல்லாம் குறைஞ்சிடும். त्र्यम्बके जामे सुगन्धिं पुष्टिवर्धनम् ओम जोम सह सहजो ओम उर्वारुकमन्दनां चोमुखे இவர் வந்து டாக்டர் மிருத்யுஞ்சயங்கிறது டாக்டர். त्र्यम्बके जामे सुगन्धिं पुष्टिवर्धनम् ओम जोम सह सहजो ओम उर्वारुकमन्दनां त्र्यम्बके जामे सुगन्धिं पुष्टिवर्धनम् ओम जोम सह सहजो ओम मूलमन्त्र ओम जोम सह सहजो ओम उर्वारुकमन्दनां चोर्मुखे मामृतादे त्र्यम्बके जामे सुगन्धिं पुष्टिवर्धनम् ओम जोम सह सहजो ओम उर्वारुकमन्दनां चोर्मुखे मामृतादे त्र्यम्बके जामे सुगन्धिं पुष्टिवर्धनम् ओम जोम सह सहजो ओम उर्वारुकमन्दनां मुख्य मामदा आते त्र्यम्बके जामे सुगन्धिं पुष्टिवर्धनम् ओम जोम सह सहजो சொல்ற வரைக்கும் சொல்லுங்க தப்பில்லை.
त्र्यंबके जामे ओम सह सहजो ग्राम जोर्मुचे मामृताते त्र्यंबके जामे ओम सह सहजो त्र्यंबके जामे ओम सह सहजो ग्राम जोर्मुचे மாமே அவளுக்கு கொடுங்க எங்களுக்கே கொடுத்துருக்காங்க காலி ஆடுங்க ஓம் ஜோம் சஹ சஹஜோ மோம் பர்வார் வந்தராம் வந்தவால கவனிங்கோ வேண்டாம் வேண்டாம் ஓம் ஜோம் சஹ சஹஜோ மோம் பர்வார் வந்தராம் ஜோம் சே மாம் பிதாதே त्र्यंबके जामे ओम जोम सह सहजो मोम द्वार मंदराम चर्मुक्षे मां ददाते त्र्यंबके जामे वंद्यं विष्णुवर्धनम् ओम जोम सह सहजो मोम द्वार मंदराम चर्मुक्षे मां ददाते परमागतिः अभयपुरदत्ताक्षे क्षेत्रज्ञाचर्ये विच योग योग विधानेता प्रधान पुरुषः संभवा पावना पद्दा प्रवर प्रवरेश्वरः स्वयंभो संवरादित्य पुष्कराक्ष महाशनः अनादिनन्दनाधाता विधाता दासुरतमः अप्रमेयो श्रीकेश पद्मनाभो वरप्रभुः ऋष्यकर्मा मनस्सुता श्रीविष्णुध्रुवः अग्राह्यस्ता ईशानप्राणदप्राणा ज्येष्ठ प्रजापतिः हिरण्यगर्भो भोगर्भो ईश्वर विक्रमे धन्वे मेधावी विक्रमक्रमः अनुत्तमोत्तरादर्श कृतज्ञ कृतः सुरेश शर्म विश्वरेता प्रजापवः अह संवत्सरो व्याल अथ सर्वेश्वर सिद्धिर्षाहि वसर्वसमना सत्यसमात्मा समिदस्समः अमोघ पुण्डरीकाक्ष रुद्रामहेश्वरा वप्रविश्वयोनिश्रवाः अमृतशाश्वतस्थानवरारोह महादेवाः वेदा वेदव्यङ्गा वेदाङ्ग वेदविक्रमिः लोकाध्यक्षसुराध्यक्षो चतुरात्मा चतुर्व्यः राजष्टं भोजनं भोक्ता उपेन्द्र वामन प्राप्तर्मो वेद्यो वैद्यसदा योगी वीरः माधव मधुः महेश्वासो महे भद्रा श्रीनिवासदाङ्गते अनिरुद्धसानन्दो मरीचतनुमो हंसदवर्धो भुजगोत्तमः हिरण्यनाभ सदवा पद्मनाभ प्रजापतिः गुरु गुरुतमो दाम सत्य सत्यपराक्रमः अह संवत्कर वर्णेधरेणधरणेधरः सुप्रदान प्रसन्नात्मा विश्वकविश्व सत्कर्ता सत्कदस्थान जन्नारायणो नरः असंज्ञेयो प्रमेयात्मा सिद्धार्थ सिद्धिदङ्कल्प सिद्धिसाधनः दिशाये सुभजात मे महेन्द्र
अभिज्ञाता सहस्रांशर आदिदेवो महादेवो देवे गोविंद सुखेन कनगांगति वेदास्वांगो दक्षिणो संघर्षणो चिदगा वारुणो वृक्षपुष्कराक्ष महामनाग देवान्मगानन्दे वनमाली गणायुधगा आदित्योजो राजस्य सखिस्वर्गसत्तमः गन्धागण्डवर्षद्धारणो द्रवणप्रदगा विस्पृक्षर्विख्यास वाचस्पतिरेणुजगा सामासाम गच्छाम निर्वाणं वेदजं सन्यासकर्तमत्सान्दो निश्चाशान्तिपरायणं स्वाङ्गशान्तदस्पृष्टाकुमजकुपरायजयगा भोगिसौगोपजन्मोप्तांशमाक्षोंशप्रिया मणिवर्ते निवृत्तात्मा सुष्ठेत्ताक्षमित्सवत्सा श्रीवासश्रीवदेश्यमदामरगा श्रीनिवासश्रेणिदेशिवान् श्रीधरश्रीरस्ते श्रीमान् लोकत्रियाश्रेया सच्चत्संगदानन्दो नन्द्यज्योतिनेश्वरगा निजात्मा देयात्मा सत्येभ्यस्तनसंशयगा अक्षष्माणकुम्भसिद्धात्मास्वादनः अनिरुद्धा प्रजरप्रज्ञं नामदेवक्रम कालदेवी हावीर सूरजनेश्वरलोगात्मा दुर्वागेन्द्रकेतुव्यक्तिन्द्रायणी रामदेव कामः कामी कान्तकृतागमः अनन्देशो वरिवृष्टवीरो नन्दो धनञ्जय ब्रह्मण्या ब्रह्मविक्रमः ब्रह्मवर्तनः ब्रह्मब्राह्मणो ब्रह्मे ब्रह्मज्ञोब्राह्मणप्रेगा महाक्रमो महाकर्मा महातेजामः महागर्जुर्महायज्ञा महायज्ञो महागति सव्यस्तव प्रियस्तोत्रं सुदस्तोदारणं प्रेगा पूरयिता पुण्यकीर्तिर्नामेगा मनोजवस्ये सगरोस्त्रेदा वसुप्रदया वसुप्रदा वासुदेवो वसुप्रसमनागतिगे विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिर्व्यक्त सदमूर्तिस्दान प्रणयसवक्यं यत्तत्सदमनत्वं भगवन्तर्णोनादो माधवो भक्तवत्स सुवर्णवर्णो हेमाङ्गो वराङ्गचन्द्राङ्गति गिरहाजनवंशोन्यो हृदाजीरसलच्छलः मानीमान्यो मान्यो लोकस्वामी द्रोदर् मेधामेधोजन्य सत्यमेधातरादरगा मेजो विजो जिदरसर्वयुक्तप्रदाम्रगा विग्रहाविग्रहोणीनस्तुलोकदागदिगा सदर्मूर्तिर्भावचर्योगचर्विधि सदरात्मा जन्मावचर्वेदविजयगपाद महावर्तो निवृत्तात्मा दुर्गमादुर्गमादुर्गोदराहर्षोदरारिगा स्वाङ्गोलोकधारण्यस्वन्दरवर्तनः निर्गर्मा उद्भवत्सुन्दरस्वरोनामसरोजनः उद्योवाजिदृष्टिङ्गे जयन् सर्वविषये सुवर्णविदस्वत्सर्वागेश्वरेश्वरगा आदितो महादत्तो महाभूतं कुमदक्कुन्दरक्कुन्दपद्यं यत्पावनलगा कुमदांशं नमृतवत् सर्वज्ञ सुलभत्सुप्रदच्चित्तचतुर्जच्चत् अमूर्तिरणभोजिन्यो भयजत्मेनाशनः दत्तोलो गुणवन्यन्तुरोन्मान् अदस्वजस्वास्य प्राक्तं सवंसवर्धनः आरोग्य योगी योगी सत्सर्वकाम आश्रमश्रमणक्षानत् सुवर्णो वायुवागणः वेदो दण्डो नमिदानमः सत्य सत्यधर्मपरायण अभिप्राय प्रियार्गोर्य प्रेतिवर्तनः विगायसदगर्सोजर्सौरजर्पुजभक्तिवर्ग कविर्विरोजनः सविधालविरोजनः अनन्तर्गतभुद्भोक्ताश्चौनिकजोकृतः अनिर्विण्ण सदामर्षि लोकाधिष्ठानमद्भुतः सनातनादनवक्तविरक्तविरम्यः सत्यसत्यग्रस्तस्ते सत्यभुस्तस्य शब्दादिगशब्दशकशरसर्वरीग्रगः अश्रूरप्ये श्रोदक्षो दक्षिणाम्रगः सिद्धत्तमो गीतवय पुण्यचरणकीर्तनः उद्धारणो दुष्कृतिः पुण्यो दुष्पुण्यनाशनः वीरहारक्षणसन्दो जीवनपरिवर्तितः
अनन्तरूपो नन्दश्री जयमन्यर्भयामि तदुरस्रोगवीराभ्यामिति सोऽत्यादिशोत् अनादिर्भूर्भो लक्ष्मी सुविरोर्या जनराजन्मादिर्भीमो भीमपराक्रम आधारणि योदादा पुष्परागप्रजागरः उद्भाससुदाचार प्राणदप्रणव प्रमाणं प्राणनिलय प्राणदप्राणदीव तत्त्वं तत्त्वदेगात्मा जन्ममृत्यु पूर्ववसस्वरचार सविधा ब्रह्मजामः यज्ञाज्ञं द्वैज्ञवागनः यज्ञान्तवृत्तज्ञमन्नमन्नादेव च आत्मयोनिसंजातो वैज्ञानस्वामिका देवगीनन्दनस्यश्चाक्षिसप्राप्त सङ्गब्रह्मन्दगेचक्रे साङ्गजन्वागदादनगा उदाङ्गवाणि हर्षोत्तर सर्वप्रणायदगा श्री सर्वप्रणायद ओं नमः इति देशाङ्गे श्री कर्मे श्रीमान नारायण विष्णु वासुदेव वृक्षद मनमणि देशाङ्गे श्री श्रीमान नारायण विष्णु वासुदेव वृक्षद